हरि ओम मित्रस्य दर्शने धृतस्रवो देवस्य सानसिं सत्यं चित्रस्रवस्तमम् मित्रजनान् यातयति प्रजानन् मित्रोदाधार पृथिवी मुतद्याम् मित्रः कृष्टेर्नमिषाभिषष्टय सत्याय हव्यं हृतवद्विधेम प्रसमित्रमर्तोऽस्तु प्रयस्वान्यस्त आदित्य शिक्षतव्रतेन न हन्यते न जीयते त्वतो नैनमगुंहो स्नात्यन्ते तो न दूरात् ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मृत्युञ्च हिरण्ययेन सविता रथेन देवो यात भुवना विपश्यन् उद्वयन्तमसत्परिपश्यन्तो ज्योतिरुत्तरम् देवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम् उदित्यञ्जयतवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं चित्रं देवानामुदगादनेकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राप्य वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगदस्तस्थुषश्च तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतगं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजेतास्याम शरदः शतं जोक्षसूर्यं दृशे यवदगान्महतोर्नवाद्भ्राजमानशरीरस्य मध्यात् समावृषभोलोहि ताक्षसूर्य विपश्चिन्मनसा पुनातु इमं मे वरुण श्रुधे हवमत्याजमृडय त्वामवस्युराजगे तत्त्वायामि ब्रह्मण वन्दमानस्तदासास्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोद्युरुजगं समानाय प्रमोषीः यच्छिद्यते विशो यथा प्रदेव वरुणव्रतं मिनेम सत्यवद्यवे यत्किञ्चेदं वरुणदैव्ये जनाभिद्रोहं मनुष्याश्चरामसि अचित्ते यत्तव धर्मायुयोऽपि ममानस्तस्मादेन सो देवरीरिषः कितवासो यद्रिपुर्नदेवे यद्वाघा सत्यमुतयन्न विद्मा सर्वाताविश्यासिथिरेव देवाथा देस्याम वरुणप्रयासः